गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यमाक्षभिर्यजत्रः स्थिरैरङ्गैस्तुष्टुवासास्तनूभिः वेशेम देवा हितमेदायु। स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदः स्वस्ति नास्तक्षर्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपते, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेवं सर्वं खल्विदं ब्रह्मासि, त्वं साक्षात् आत्मसि नित्यमृतं वच्मि सत्यं वच्मि। अवद्मम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवाञ्चानमवशिष्यम् अवपश्चात्तात् तव पुरस्ततात् उत्तरात्तात् तव दक्षिणात्तात् तव चोर्धातात् तव धारातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्मयस्थं चिन्मया त्वमानन्दमयस्थं ब्रह्ममया त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्तत्तिष्ठति सर्वं जगदिदं तैले मेषति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। ब्रह्मत्वं विष्णुत्वं रुद्रत्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारवर्तरः अर्धेन्दुरस्य कारेण रुद्रम् एतत्तमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराच्यन्तरूपं बिन्दुत्तररूपं नादसन्धानं संहिता सन्धिः चैषा गणेशविद्या गणकऋषि निच्युत् गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणं व्रजं च वर्धमस्ते बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टे द्वौ प्रकृते पुरुषात् परं। नमो व्रातपतये नमो गणपतये नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय वरदमूर्तेय नमो नमः। गणपती बाप्पा मोरया। गणपति बाप्पा मोरया। मंगलमूर्ति मोरया। मंगलमूर्ति मोरया। आपको ये पहले डाल दो, आपका अक्षत एक एक डाल दो। कोई नहीं।